श्रीगुरुभ्यो नमः। अस्तु, कालविभागस्य केचन अंशाः अवशिष्टाः सन्ति। अयम् अंशः ह्यः चर्चितः आसीत्। भवन्तोऽपि नोट् कुर्वन्तु यत् एकं वर्षं 12 मासाः, विशेष एकस्मिन् दिवसे षष्टिः नाडिकाः, एका नाडिका नाम 24 मिनिट्स्, षष्ट्या विनाडिकाभिः एका नाडिका भवति इत्यादिकाः विभागाः अपि भवन्तः स्मर्तुमर्हन्ति। इत्यादिकान् विभागान् भवन्तः स्मर्तुमर्हन्ति। केनचित् इदं पृष्टमासीत्, तत्र त्रुटिः नाम का इति। त्रुटिः रेणुः लवः लीक्षकञ्चेति चत्वारः प्राणस्य अवयवाः। तन्नाम प्राणः इति अस्माभिः उक्तं यत् दशानां दीर्घाक्षराणाम् उच्चारणकालः एकः प्राणः। गुरुवक्षरैः केन्दुमितैः असुः। तस्य प्राणस्य नो चेत् अनेनैव क्रमेण आगच्छेम। यत् सूच्याभिन्ने पद्मपत्रे त्रुटिरित्यभिधीयते। सूच्या पद्मपत्रस्य भेदनकालः त्रुटिः इत्युच्यते। सूच्या पद्मपत्र भेदनकालः। तस्य षष्ट्या त्रुटिभिः रेणुः, षष्ट्या रेणुभिः एकः लवः, षष्ट्या लवैः एकं लीक्षकं, षष्ट्या लीक्षकैः एकः प्राणः इति विभागाः दर्शिताः। अतः एते सर्वेपि एवं तत्र टैपो वर्तते। अत्र 54000 इति स्यात्। मया अस्तु, अत्र 1/5400 इति इदं कर्तव्यमस्ति। भवद्भिः तथा गृह्णन्तु। धन्यवादाः। एवञ्च इदं भवन्तः द्रष्टुं शक्नुवन्ति। प्राणस्य षष्टितमो भागः लीक्षकं, लीक्षकस्य षष्टितमो भागः लवः, लवस्य षष्टितमो भागः रेणुः, रेणोः षष्टितमो भागः त्रुटिः इति। एते सर्वेपि योगिप्रत्यक्षाः, न तु अस्मत्प्रत्यक्षाः। तस्मात् हेतोः अस्माकं व्यावहारिके काले एतेषां गणना न कृता वर्तते। व्यावहारिकः कालस्तावत् प्राणैः षड्भिः प्राणैर्विनाडी स्यात् इति प्राणः तदूर्ध्वं च कालगणनायां मानुषव्यवहारे स्वीकृतः द्रष्टुं शक्यः अस्माभिः। अस्तु, अग्रे गच्छेम। अन्यविधोऽपि कालभेद, अन्यविधापि अत्र एकः प्रकारः उक्तः। अन्योपि प्रकारः सिद्धान्तशिरोमणौ द्रष्टुं शक्यः। एतस्मिन्नपि अमरकोशेऽपि वयं पश्येम, द्रष्टुं शक्नुमः यत् 18 निमेषास्तु काष्ठा, तत्र योक्ष्णोर्निमेषः कथितो निमेषः इति सिद्धान्तशेखरे कथ्यते। अक्षिपक्ष्मनिमेषणार्थं यावान् कालः, नाम एकवारं ब्लिङ्क् कर्तुं यावान् कालः, तावान् कालः निमेषः इति। तन्नाम तत्र सा क्रिया निमेषशब्देन कथ्यते। उन्मेषः तन्नाम उन्मीलनम् उन्मेषः इत्युच्यते, निमीलनं निमेषः इत्युच्यते। निमेषार्थं यावान् कालः स कालो निमेषशब्देन कथ्यते। अक्ष्णोर्निमेषः कथितो निमेषः इति सिद्धान्तशेखरे तद्वचनम्। अक्ष्णोर्निमेषस्य 30तमो भागः तत्परः, तत्परस्य 100तमो भागः त्रुटिः इत्यपि कश्चन विभागः, सूक्ष्मविभागः उक्तः वर्तते। सोऽपि द्रष्टुं शक्यः। स्थूलविभागाः, तन्नाम निमेषादारभ्य कालविभागाः एवम् उक्ताः सन्ति यत् 18 निमेषास्तु काष्ठा, 18 निमेषैः काष्ठा। अत्र वीक्षताम्। निमेषैर्धृतिभिश्च काष्ठा, त्रुटिः निमेषैः धृतिभिः काष्ठा, धृतिभिः निमेषैः एका काष्ठा भवति। काष्ठा शब्दस्य दिक् इत्यर्थोऽपि वर्तते, परन्तु अत्र काष्ठा इति कालपरिमाणवाचकः शब्दः। 30 ताः कलाः, अपि च काष्ठा तत्त्रिंशता सद्गणकैः कलोक्ता। तत्त्रिंशता काष्ठानां 30 काष्ठाभिः एका कला, 30 कलाभिः एका नाक्षत्रघटिका। 30 कलाः इस् इक्वल् टु एका नाक्षत्रघटिका। 30 कलार्क्षी घटिका इति उच्यते।
क्षणस्यान्नाडीद्वयम् द्वाभ्यां नाडिकाभ्याम् एकः क्षणः क्षणः इत्यपि उच्यते मुहूर्तशब्देनापि सह कथ्यते घटिकाद्वयम् एकः क्षणः इति तत्र वयं तावत् क्षणशब्दस्य शब्दं विभिन्नेषु अर्थेषु प्रयुञ्ज्महे क्वचित् अल्पकालः इत्यर्थे क्षणशब्दं प्रयुञ्ज्महे मुहूर्तशब्दमपि तथैव अल्पकालः इत्यर्थे मुहूर्तं तिष्ठ मुहूर्तमात्रं प्रतीक्षस्व वेट फॉर अ व्हाइल इत्यर्थेपि मुहूर्तशब्दं प्रयुञ्ज्महे परन्तु मुहूर्तशब्दस्य घटिकाद्वयम् इत्यर्थेपि प्रयोगः अस्माभिः अत्र द्रष्टुं शक्यः क्षणः इति शब्दोऽपि तस्मिन् अर्थे प्रयुज्यते 30 तत्र 30 क्षणैः एकं दिनम् इति कालविभागः सिद्धान्तशिरोमणौ उक्तः द्रष्टुं तत्त्रिंशता सद्गणकैः कलोक्ता 30 कलार्क्षी घटिका क्षणस्यान्नाडीद्वयम् तैः खगुणैर्दिनञ्च इति तत्र शिरोमणा उक्तम् अनुसन्धातुं शक्यम् इदं मया उक्तमेव वर्तते अतः लोकानाम् अन्तकृत् कालः कालोऽन्यः कलनात्मकः सद्विधा स्थूल सूक्ष्मत्वात् अत्रापि टैपो वर्तते स्थूल सूक्ष्मत्वात् मूर्तश्चामूर्त उच्यते प्राणादिः कथितो मूर्तः त्रुट्याद्यः अमूर्तसंज्ञकः षड्भिः प्राणैः विनाडी स्यात् तत्षष्ट्या नाडिकास्तुता नाडीषष्ट्या तु नाक्षत्रम् अहोरात्रं प्रकीर्तितं तत्त्रिंशता भवेन् मासः सावनः अर्कोदयैस्तथा तत्त्रिंशता मासः भवेत् तन्नाम नाक्षत्रमासः भवेत् अर्कोदयैः 30 अर्कोदयैः सावनः मासः भवेत् इत्यभिप्रायः इदं सूर्यसिद्धान्ते उक्तम् अर्थोऽपि सुबोधः अहं विवृतवान् अस्मि अतः अधुना अधिकं न विवृणोमि इदानीम् एतदस्माभिर्द्रष्टव्यं तद्वादश सौरवर्षपर्यन्तं वयम् आगताः एवं किल मासैर्द्वादशभिर्वर्षम् इत्येतावत्पर्यन्तं वयम् आगताः अधुना उच्यते दिव्यं तदः उच्यते 12 सौरमासाः एकं सौरं वर्षं तत् देवानाम् अहः देवानाम् अहोरात्रम् अस्माकं सौरं वर्षं देवानाम् अहोरात्रम् तत्रापि सुरासुराणाम् अन्योन्यम् अहोरात्रं विपर्ययात् सुरासुराणां देवानां राक्षसानां च अन्योन्यम् अहोरात्रं विपर्ययात् विपर्ययेण अहोरात्रं तन्नाम सूर्यः मेषादिषु षट्सु राशिषु यदा सञ्चारं कुर्वन् भवति तदा देवानाम् अहः तुलादिषु षट्सु मासेषु यदा सञ्चरति तदानीं राक्षसानाम् अहः तदन्यः कालः रात्रिः इति तत्र उक्तं वर्तते तत् अस्माभिरनुसन्धातुं शक्यम् एवञ्च अस्माकम् एकं सौरं वर्षं देवानां राक्षसानां च एकम् अहोरात्रं भवति तद्वादश सहस्राणि चतुर्युगमुदाहृतम् देवानां 12 सहस्र वर्षाणि तेषां वर्षाणां 12 सहस्राणि चतुर्युगम् उदाहृतम् इदं चतुर्युगम् इत्युच्यते कृतत्रेता द्वापर कलीनां समूहः चतुर्युगम् तद् 12 सहस्राणि देवानां राक्षसानां च यद् वर्षम् इत्युक्तं तस्य 12 सहस्राणि इति तत् सूर्याब्द संख्यया द्वित्रिसागरैरयुताहतैः सौरवर्षैः वक्तव्यं चेत् तन्नाम 360 मानुषवर्षाणि इस् इक्वल् टु एकं दिव्यवर्षम् एवं खलु एकं सौरवर्षं नाम देवानाम् एकं दिनम् इत्युक्तं खलु 360 दिनैः एकं वर्षं भवति तर्हि 360 सौरवर्षैः एकं दिव्यवर्षं भवति 12 सहस्राणि सौरवर्षाणि 12 सहस्रं सौरवर्ष दिव्यवर्षाणि नाम 12,000 into 360 इति यदा क्रियते तदानीम् एकस्मिन् कल्पे कति सौरवर्षाणि सन्ति इति ज्ञायते तत् द्वित्रिसागरैः अयुताहतैः द्वित्रिसागराः 432 अयुताहताः अयुतं नाम 10,000 तैः तेन गुणिताः तन्नाम 43,20,000 वर्षाणि भवन्ति सौरवर्षाणि भवन्ति 43,20,000 वर्षाणि संध्या संध्यांश सहितं विज्ञेयं तच्चतुर्युगम् तस्य
तन्नाम इदं चतुर्युगं महायुगम् इत्यपि उच्यते चतुर्युगम् इत्यपि उच्यते तन्नाम 43,20,000 वर्षाणि चतुर्युगं तन्नाम कृतत्रेता द्वापर कलीनां समूहः चतुर्युगम् इत्युच्यते तावान् कालः चतुर्युगम् इत्यर्थः तस्य कृतादीनां व्यवस्था इयं धर्मपाद व्यवस्थया कृतादीनां व्यवस्था तर्हि कृतयुगस्य प्रमाणं किं त्रेतायुगस्य प्रमाणं किम् इति जिज्ञासायां समाः चत्वारः भागः न तत्र एवमुच्यते यत् आहत्य यावन्ति वर्षाणि 43,20,000 इति यावन्ति वर्षाणि उक्तानि तत्र तत् तेषां 10 भागाः कर्तव्याः अत्र अग्रे वर्तते युगस्य 10मो भागः चतुस्त्रिद्वेकसङ्गुणः धर्मपादव्यवस्थया तन्नाम कृतयुगे धर्मस्य 4 पादाः त्रेतायुगे धर्मस्य 3 पादाः द्वापरयुगे धर्मस्य 2 पादौ कलियुगे धर्मस्य 1 पादः इति वयं वदामः खलु धर्मः एकेन पादेन तिष्ठति द्वापरे धर्मः द्वाभ्यां पादाभ्यां तिष्ठति इति उच्यते खलु तर्हि तद्वदेव युगस्य 10मः भागः तन्नाम 43,20,000 वर्षाणि डिवाइडेड बाय 10 इंटू 4 एकत्र अपरत्र इंटू 3 अपरत्र इंटू 2 अपरत्र इंटू 1 इति कर्तव्यम् युगस्य 10मो भागः चतुस्त्रिद्वेकसङ्गुणः क्रमात् कृतयुगादीनां प्रमाणं भवति क्रमेण कृतयुगादीनां प्रमाणं भवति तन्नाम 43,20,000 डिवाइडेड बाय 10 इति क्रियते चेत् 4,32,000 इति भवति खलु 4,32,000 इंटू 4 इति क्रियतां कृतयुगस्य प्रमाणं लभ्यते 4,32,000 इंटू 3 इति क्रियतां त्रेतायुगस्य प्रमाणं लभ्यते 4,32,000 इंटू 2 इति क्रियतां द्वापरस्य प्रमाणं लभ्यते 4,32,000 इंटू 1 नाम तदेव 4,32,000 वर्षाणि कलियुगस्य वर्तते इति अस्माभिः ज्ञातव्यम् अत्र टेबल मध्ये इदं दिव्यमानेन दत्तम् अस्ति एतत् अहं यदा संविभक्तं करिष्यामि स्लाइड्स् यदा संविभक्तं करिष्यामि तदानीम् अहं मानुषवर्षैः परिवर्त्य अहं दास्यामि तदा भवतां तत् सुबोधं भवति इदानीं केवलं नोट् भवन्तः एवं कर्तुं शक्नुवन्ति यत् 4,32,000 कलियुगस्य प्रमाणं 8,64,000 वर्षाणि द्वापरयुगस्य 12,96,000 वर्षाणि कृतयुगस्य त्रेतायुगस्य 17,28,000 वर्षाणि कृतयुगस्य इति क्रमेण इदं भवति चतुर्युगम् तत्र सन्धिकालं तत्रैव तस्यैव कश्चन भागः सन्धिः इत्यपि उच्यते तत् इदानीं नावश्यकं वयं किञ्चित् अग्रे गच्छेम तत्रैव षष्ठांशः तत्र उदाहरणार्थं कलियुगे 4,32,000 वर्षाणि इत्युच्यते खलु तस्य 1/12 द्वादशांशः कियान् भवति इति दृष्ट्वा तावन्ति वर्षाणि कल्यादौ सन्धिकालः अन्ते पुनः तस्य द्वादशांशः कल्यन्ते सन्धिकालः इति सन्धिकालः इति अस्माभिः द्रष्टव्यं सन्धिकाले वैपरीत्यानि भूयांसि भवन्ति अस्तु अनेन क्रमेण इदम् उक्तं वर्तते ततश्च एवं चतुर्युगम् इति यदुक्तं युगानां सप्ततिस्सैका मन्वन्तरमिहोच्यते सैका सप्ततिः युगानां 70 एकसहिता सैका एकेन सहिता सैका सप्ततिः 71 महायुगैः एकं मन्वन्तरं भवति युगानां सप्ततिस्सैका मन्वन्तरमिहोच्यते 71 महायुगाः एकं मन्वन्तरम् एकः मनुः तस्य अन्ते कृताब्दसंख्यः सन्धिः कृतयुगे यावन्ति वर्षाणि तद्वर्ष तन्मितं कृताब्दः तन्नाम कृतयुगस्य या मितिः तन्मितः सन्धिकालः द्वयोः मन्वन्तरयोः मध्ये भवति इत्यर्थः कृताब्दसंख्यया एवं तस्मात्
तन्नाम एकं मन्वन्तरम् आदौ तन्न मन्वन्तरस्य आदौ एकः सन्धिः मन्वन्तर सन्धिः 17,28,000 कृतयुगस्य वर्षाणि तावन्ति खलु 17,28,000 तावन्ति वर्षाणि आदौ सन्धिः प्रथममन्वन्तरं पुनः सन्धिः पुनः द्वितीयमन्वन्तरं पुनः सन्धिः पुनः मन्वन्तरम् इति 71 चतुर्युगाः एकं मन्वन्तरं मन्वन्तराणां मध्ये एकैकः सन्धिः इति चतुर्दशसु मन्वन्तरेषु आहत्य 15 सन्धयः भवन्ति आहत्य 15 सन्धयः भवन्ति एतत् सर्वं योजयेम चेत् आहत्य 14 मन्वन्तराणि भवन्ति एकस्मिन् कल्पे इदानीम् अग्रे एकस्मिन् कल्पे ससन्धयस्ते मनवः कल्पे ज्ञेयाश्चतुर्दश एकस्मिन् कल्पे 14 मनवः इत्युच्यते कृतप्रमाणः कल्पादौ सन्धिः 15 स्मृतः आहत्य 15 सन्धयः किमर्थं 14 मन्वन्तराणाम् अन्ते एकैकः सन्धिः कल्पस्य आदौ नाम प्रथममन्वन्तरस्य आदावेव अन्यः सन्धिः एवम् आहत्य 15 मन्वन्तरसन्धयः तदानीम् एकं मन्वन्तरं नाम 71 14 मन्वन्तराणि तर्हि 71 इंटू 14 इति क्रियतां 994 इति प्राप्यते 71 इंटू 14 इज इक्वल टू 994 इति प्राप्यते ये कृतयुग प्रमाणः सन्धिकालः इत्युक्तं खलु कृतयुग प्रमाणः सन्धिकालः 15 कृतयुगानां वर्षाणि कृतयुग वर्षाणि 15 गुणितानि यदा क्रियन्ते तर्हि आहत्य 6 मन्वन्तर प्रमाणमेव लभ्यते 6 महायुग प्रमाणं लभ्यते ये तद् भवन्तः गणयित्वा अहं तदपि कदाचित् स्लैड् मध्ये प्रेषयिष्यामि एवञ्च तद् गणितमपि एवमेव 4/10 इंटू 15 इति क्रियते चेदपि तत् प्राप्यते आहत्य 6 महायुगानि सन्धिकाले भवन्ति एवञ्च 994 + 6 इज इक्वल टू 1000 इत्थं युगसहस्रेण भूतसंहारकारकः कल्पो ब्राह्मम् अहः प्रोक्तं शर्वरी तस्य तावती युगसहस्रेण भूतसंहारकारकः कल्पः एकः कल्पः 14 मन्वन्तरैः एकः कल्पः स च कल्पः युगसहस्रेण तन्नाम 14 मन्वन्तराणि नाम 994 सन्धीनां तत्र 6 महायुगानि आहत्य 1000 महायुगानि भवन्ति एकस्मिन् कल्पे इदं मनसि कर्तव्यम् इत्थं युगसहस्रेण भूतसंहारकारकः कल्पो ब्राह्मम् अहः प्रोक्तम् एकः कल्पः गीतायां सहस्रयुगपर्यन्तम् अहर्यत् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहो रात्रविदो जनाः इति उच्यते सहस्रयुगपर्यन्तम् अहः यत् ब्रह्मणो विदुः इत्युच्यते ब्रह्मणः अहः सहस्रयुगपर्यन्तम् तन्मिता पुनः रात्रिः इत्युच्यते तदपि एतत् संवादित्वेनैव अस्माभिः द्रष्टुं शक्यते एतादृशः एकः कल्पः ब्रह्मणः अहः पुनः तन्मिता पुनः रात्रिः तदपि मनसि कार्यं यत् कल्पस्य आदौ सर्वाणि सृज्यन्ते सृष्टिः नाम तस्मात् ब्रह्मणः बहिरागच्छन्ति इत्यर्थः यतो वा इमानि भूतानि जायन्ते इत्युच्यते खलु ततः इमानि भूतानि उत्पद्यन्ते सृज्यन्ते कल्पान्ते तन्नाम दिनस्य अन्ते सर्वाणि पुनः तत्रैव उपसंहृतानि भवन्ति इति तात्पर्यं तस्य तावती शर्वरी शर्वरी रात्रिः तन्मिता एव तस्य रात्रिः इति एतादृशानि पुनरपि अस्माभिः मनसि कर्तव्यानि यत् कल्पद्वयेन एकम् अहोरात्रं 360 अहोरात्रैः एकं वर्षं तादृशानि 100 वर्षाणि तस्य आयुः ब्रह्मणः आयुः इत्युच्यते परमायुष्यतं तस्य तया होरात्र संख्यया आयुषोर्धम् इतं तस्य आयुषः अर्थम् इतं नाम गतम् इदानीं यः ब्रह्मा वर्तते तस्य
आयुषः अर्धं गतं तन्नाम तस्य 50 वर्षाणि व्यतीतानि शेषकल्पोऽयमादिमः द्वितीये अर्धे तस्य जीव आयुषः द्वितीये अर्धे अयम् आदिमः कल्पः इति तन्नाम सृष्टि आदितः एतावत्पर्यन्तं कियान् कालः गतः इति अनेन अस्माभिः ऊहितुं शक्यः। एतस्मिन्नपि अस्माकं नित्यनैमित्तिकादिकर्मसु आदौ सङ्कल्पः इति क्रियते। तत्र देशकालयोः उच्चारणं क्रियते। देशकालो सङ्कीर्त्य इति कथ्यते। तत्र कालस्य सङ्कीर्तनं वयम् एवं कुर्मः। आद्य ब्रह्मणः द्वितीयपरार्धे इदानीं ब्रह्मणः आयुषः अर्धं गतं। ब्रह्मणः आयुषः सम्पूर्णः भागः यः वर्तते तस्य पर इति नाम। तस्य परस्य अर्धं गतं द्वितीयार्धम् इदानीं प्रवर्तते। अतः आद्य ब्रह्मणः द्वितीयपरार्धे इति वदामः। तत्र इदानीं ब्रह्मणः दिनं यत् प्रवर्तते अस्य दिवसस्य अस्य अयं कल्पः यः वर्तते एषः श्वेतवराह कल्पः। श्वेतवराह इति भगवतः विष्णोः यः अवतारः हिरण्याक्षं संहर्तुं सः श्वेतवर्णः वराहः। तस्मात् श्वेतवराह कल्पे इत्युच्यते। 14 मनवः इत्युक्तं खलु। 14 मन्वन्तराणि इति। तत्र एकैकस्य मनोः एकैकं नाम वर्तते। स्वायम्भो मनुरभूत् प्रथमस्ततोमि स्वारोचिषोत्तमजतामसरैव ताख्याः षष्ठस्तु चाक्षुष इति प्रथितः पृथिव्यां वैवस्वतस्तदनु सम्प्रति सप्तमोऽयम्। प्रथमः मनुः स्वायम्भुवः, द्वितीयः स्वारोचिषः, तृतीयः उत्तमजः, चतुर्थः तामसः इति क्रमेण वैवस्वतस्तदनु सम्प्रति सप्तमोऽयम्। इदानीं यः मनुः प्रवर्तते अयं सप्तमः। अस्य नाम वैवस्वतः इति। वैवस्वत इति विवस्वान् नाम सूर्यः। विवस्वान् सूर्यः, तस्य पुत्रः वैवस्वतः। यत्र रघुवंशेऽपि वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् इति उक्तं भवन्तः स्मर्तुं शक्नुवन्ति। एवञ्च अयं यः मनुः प्रवर्तते अस्य वैवस्वतः इति नाम। तस्मात् वैवस्वतमन्वन्तरे 28तमे एकैकस्मिन् मन्वन्तरे कति महायुगाः भवन्ति? 1सप्ततिः मन्वन्तरं तु दिव्यानां युगानाम् 1सप्ततिः इति कोशेऽपि उक्तं भवन्तः स्मर्तुं शक्नुवन्ति। 1सप्ततिः चतुर्युगानि। तत्र 27 युगानां त्रिघनो गतः इत्युच्यते। 27 महायुगानि अतीतानि सन्ति। अतः 28तमे इति वयं वदामः। 28तमे महायुगे कलियुगे, तत्र कलियुगे अस्मिन् वर्तमाने महायुगेऽपि कृतत्रेता द्वापर युगाः गताः, कलियुगः प्रवर्तते। तस्य प्रथमपादे कलियुगे आहत्य कति वर्षाणि सन्ति? 4,32,000 इति उच्यते खलु। तर्हि इदानीं केवलं 5,000 किञ्चित् अधिकानि वर्षाणि अतीतानि सन्ति। तस्मात् वयं प्रथमे पादे स्मः इति। अतः इतोपि धर्मः भूयान् अवशिष्टः अस्ति। धर्मस्य क्रमिकः ह्रासः 25% इदानीम् अस्ति। क्रमेण शनैः शनैः तस्य ह्रासः कलियुगस्य अन्ते शून्यं भवति इति तात्पर्यम्। अस्तु नाम। एवञ्च द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे 28तमे कलियुगे प्रथमपादे इत्येतावत्पर्यन्तं कालस्य तदूर्ध्वं देशस्य जम्बूद्वीपे समग्रं यत् भूगोलः वर्तते तत्र उत्तरगोलार्धं भूमध्यरेखातः उत्तरगोलार्धं जम्बूद्वीपशब्देन कथ्यते। जम्बूद्वीपे तत्र पुनः भारतवर्षे इत्यादिकं कथ्यते। तत् वै नावश्यकमधुना। एवम् उक्तं भवन्तः द्रष्टुं शक्नुवन्ति। अस्तु, वयम् अग्रे गच्छेम। एवं कालस्य त्रुटितः आरभ्य प्रलयपर्यन्तम्। अत्र इतोपि कतिपयानि स्वारस्यानि सन्ति। वटेश्वरः सः एवं वदति यत् ब्रह्मणः 7.5 वर्षाणि गतानि इति वटेश्वरः वदति। वटेश्वरसिद्धान्तः। अतः भास्कराचार्यः वदति तथा वर्तमानस्य कस्य आयुषोर्धं गतं। कस्य नाम ब्रह्मणः। कः शब्दस्य ब्रह्मा इत्यर्थः। ब्रह्मणः आयुषः अर्धं गतम् इति वदन्ति।
गतं सार्धवर्षाष्टकं केचिदूचुः केचित् सार्धवर्षाष्टकं गतम् इति वदन्ति इत्यपि एतादृशमस्ति। पुनश्च एकं स्वारस्यं नाम भूमेः आयुः कियत् इति यदा केचन तद्विषये अभिप्रायान् प्रकटितवन्तः सन्ति आधुनिकाः भौतशास्त्रज्ञाः, तत्र या भूमेः वयः यदुक्तं वर्तते तत् अनेन संवादं भजते। तन्नाम कल्पादितः एतावन्ति वर्षाणि इति यद् वयं वदामः, किञ्चित् साम्यं दृष्टं कदाचित् अग्रे तत् चर्चयितुं शक्ष्यामः। भवन्तोऽपि किञ्चित् तत् दृष्ट्वा आगच्छन्तु, कदाचित् अग्रे वयं चिन्तयितुं शक्ष्यामः। तन्नाम केवलम् अत्र तावत् तस्य भूमेः आयुः, भूमेः वयः एतावत् पर्यन्तं कियदिति एतत् किमपि न कृतं, केवलम् अस्माकं वचनानि यानि सन्ति तदाधारेण अत्र उक्तं वर्तते, न तु प्रयोगान् कृत्वा मृत्तिकामादाय प्रयोगः तादृशं किमपि न कृतं वर्तते। तथापि उक्तेषु वर्षेषु किमपि साम्यमस्ति वा इति भवन्तः किञ्चित् परीक्षा आगच्छन्ति। तन्नाम एतावत्पर्यन्तं कति मन्वन्तराणि गतानि, तर्हि एकैकस्मिन् मन्वन्तरे कति सौरवर्षाणि भवन्ति तत्सर्वं गणयित्वा गणयन्तु, एतदनुसारेणापि पश्यन्तु। अधुना वयम् अग्रे गच्छेम। इतः परं प्रायेण व्यावहारिककालविषये तु अस्माकं ज्ञानमस्ति एव, यत् चान्द्रमासः सौरमासः, चान्द्राः 12 मासाः चैत्रवैशाखादिनामानः तद्विषये उक्तं, सौरमासविषयेपि उक्तम्, अयनविषयेपि वयं जानीमहे एव। उत्तरायणं दक्षिणायनं चेति तस्य वस्तुतः किं नाम उत्तरायणं दक्षिणायनं चेति वयम् उत्तरत्र वयं चर्चयिष्यामः। प्रायः एका कक्षा पूर्णतया अयनचलनं कीदृशं भवति तद्विषये अभिप्रायभेदाः के सन्ति इत्यादिकं वयं द्रष्टुं शक्ष्यामः। अधिमासः इति कश्चन अस्माकं पञ्चाङ्गेषु उल्लिखितः भवति, तद्विषये किञ्चित् पश्येम। पुनश्च ऋतुविषये अभिप्रायभेदः यः वर्तते तदपि स्तोकमेव पश्येम। आदौ अधिमासः। अधिमासो नाम कः इति, असंक्रान्तिमासोऽधिमासः स्फुटः इति अधिमासस्य परिभाषा। असंक्रान्तिमासः यस्मिन् चान्द्रमासे सूर्यसंक्रान्तिः न भवति सः चान्द्रः मासः अधिमासशब्देन कथ्यते। तन्नाम कदाचित् एतादृशी स्थितिर्भवति, एकस्मात् तन्नाम सूर्यसंक्रमात् अनन्तरं चान्द्रमासः आरब्धः भवति, अग्रिम सूर्यसंक्रमात् पूर्वमेव सः चान्द्रमासः समाप्तः भवति। तन्नाम सौरस्य मासस्य दैर्घ्यम् अधिकं भवति, सूर्यः मन्दं गच्छेत्, सौरमासस्य दैर्घ्यम् अधिकं भवति, तन्मध्ये एव एकः चान्द्रमासः आरब्धः समाप्तिं प्राप्नोति। तादृशी स्थितिः अधिमासः इत्युच्यते। तन्नाम एकस्मिन् चान्द्रमासे सूर्यसंक्रान्तिः भवेत् एव, प्रति चान्द्रमासं मध्ये वयं सूर्यसंक्रान्तिं वयं द्रष्टुं शक्नुमः। यदि सूर्यसंक्रान्तिर् न भवति तर्हि सः मासः अधिमासः इति। अधिमासः शुभकर्मसु न शस्यते इति तत् फल अथवा मुहूर्तविषये तत् वयं द्रष्टुं शक्नुमः। कथमेषः अधिमासः सम्भवति इति किञ्चित् पश्येम। एतदुच्यते सृष्ट्यादौ सौरमासः चान्द्रमासश्च नाम सृष्ट्यादौ सर्वे ग्रहाः अश्विन्यादौ आसन्, मेषादौ अश्विन्यादौ आसन् सृष्ट्यादौ। तर्हि सर्वे ग्रहाः एकत्रैव आसन् इति चेत् सूर्यचन्द्रौ एकत्रैव विद्येते, तर्हि चान्द्रमासस्य आरम्भः अमावास्या तिथ्यन्तः चान्द्रमासस्य आरम्भः इति जातः। सर्वे ग्रहाः मेषादौ वर्तन्ते इति चेत् सौरमासस्यापि आरम्भः, सौरमेषमासस्यापि आरम्भः। तर्हि समाने दिवसे समाने काले सौरः चान्द्रश्च मासः आरब्धः, परन्तु चान्द्रमासस्य दैर्घ्यं 29.53 डेस्। तन्नाम एकस्मात् अमान्तात्, अमान्तः नाम अमावास्या तिथ्यन्तः, अमान्तात् द्वितीयम् अमान्तं यावत् सावनदिनानि, नाम चान्द्रमासे चान्द्रदिनानि कति इति चेत् 30 एव,
परन्तु चान्द्रमासे सावनदिनानि कति इति चेत् 29.53। तदेव एकस्मिन् सौरमासे सावनदिनानि कति इति चेत् 30.43। सौरमासे सावनदिनानि 30.43, चान्द्रमासे सावनदिनानि 29.53। इदं मनसि कर्तव्यम्। तन्नाम अश्विन्यादितः अथवा चैत्रशुक्लप्रतिपत्तः पुनः चैत्रशुक्लप्रतिपत्पर्यन्तं 354 किमपि डेस् आवश्यकानि भवन्ति। 354 तावन्ति दिनानि आवश्यकानि भवन्ति। तदेव सावनदिनानि आवश्यकानि। तदेव मेषादितः पुनः मेषादिं यावत् गन्तुं 365.24 सावनदिनानि आवश्यकानि। तर्हि एकस्मिन् वर्षे चान्द्रस्य सौरस्य च अन्तरं 11 दिनमितं भवति। रफ्लि अहं वदन्नस्मि, 11 दिनमितं भवति। एकस्मिन् मासे प्रायेण एकदिनं, किञ्चित् न्यूनम् एकदिनम्। अत्र वीक्षताम्, 0.9 प्राप्यते खलु। 30.43 - 29.53 इति क्रियते चेत् 0.9 इति प्राप्यते। किञ्चित् न्यूनम् एकं दिनम् अन्तरम् उत्पद्यते। तन्नाम भवन्तः दर्शाग्रतः संक्रमकालतः प्राक्, तन्नाम अमावास्यातिथ्यन्तः उभयोः सौरमासस्य चान्द्रमासस्य च आरम्भः समकाले जातः, परन्तु अमान्तः पूर्वं भवति, द्वितीया संक्रान्तिः अनन्तरं भवति। तयोर्मध्ये 0.9 दिनानाम् अन्तरं भवति। एतदन्तरं शनैः शनैः वर्धते। वर्षान्ते एतदन्तरं प्रायेण 11 दिनात्मकं भवति। द्वितीय वर्षान्ते एतदन्तरं 22 दिनात्मकं भवति। एवं यदा 33 मासाः यदा गताः तदानीम् एतदन्तनाम दर्शाग्रतः संक्रमकालस्य अन्तरम् एतत् वर्धते। वर्धमानं सत् अग्रे तादृशस्थितिर्भवति। तन्नाम इन् 33 months, आफ्टर् 33 months तादृशी स्थितिर्भवति यत् दर्शाग्रह नाम इदम् अमावास्यातिथ्यन्तः, अमावास्यातिथ्यन्ततः सूर्यसंक्रान्तिः एवं तस्य गैप वर्धते। तथा स्थितिर्भवति यत् अमावास्यातिथ्यन्तः पुनरपि एका अमावास्यातिथ्यन्तः तदूर्ध्वं संक्रान्तिः इति सा स्थितिरुत्पद्यते। सैव स्थितिः अधिमासः इत्युच्यते। भवन्तः कदाचित् गतानां केषाञ्चित् वर्षाणां पञ्चाङ्गानि पश्यन्तु। तत्र अधिमासः यदा भवति ततः प्राक्तनी स्थितिः का, तन्नाम एवं पूर्वेषु मासेषु भवद्भिरध्ययनं कर्तव्यं यत् अमावास्यातिथ्यन्तस्य संक्रान्तेश्च कियत् कथम् अन्तरं कथं वर्धमानम् अस्ति इति भवन्तः पश्यन्तु। एवं यदा एवम् अधिमासः पतति तदूर्ध्वं कथमिति पुनः पश्यन्तु। बेस्ट् एक्साम्पल् केवलं भवन्तः चैत्रशुक्लप्रतिपत्, तन्नाम चान्द्रवर्षस्य आरम्भः, पुनः सौरवर्षस्य आरम्भः। सौरवर्षस्य आरम्भः मेषादिः, सायनमेषादिः अस्त्येव। तत् एप्रिल् 15 भवति खलु। निरयणमेषादिः एप्रिल् 15 भवति खलु। भवन्तः चैत्रशुक्लप्रतिपदं पश्यन्तु। यस्मिन् वर्षे अधिमासः पतितः भवति, अधिमासः आगतः भवति, तदग्रिमवर्षे चैत्रशुक्लप्रतिपत् संक्रान्त्याः समीपे भवति। तन्नाम एप्रिल् 10 अथवा एप्रिल् 8 तस्मिन् दिवसे चैत्रशुक्लप्रतिपत् भवति। अग्रिमवर्षे चैत्रशुक्लप्रतिपत् दशभिर्दिवसैः पृष्ठतः आगच्छति। इतोप्यग्रिमवर्षे दशभिर्दिवसैः पृष्ठतः आगच्छति। तदानीम् अधिमासः पुनरागच्छति। पुनः चैत्रशुक्लप्रतिपत् एप्रिल् 10, 12 तथा आगतः भवति। भवन्तः तत् पश्यन्तु। अनेन किं कृतम्, अधिमासः इति परिकल्पना तथा वर्तते। अनेन किं कृतं, सौरचान्द्रयोः सम्बन्धः सुष्ठु परिकल्पितः, परिरक्षितः। नो चेत् सर्वं अयम् अधिमास परिकल्पना इयं यदि न स्यात् तर्हि सौरस्य चान्द्रस्य सम्बन्धः एव न भविष्यति। तथा वर्तते। तस्मात् अधिमासो नाम एषः अस्माभिः द्रष्टुं शक्यः। क्षयमासः इति कश्चित् वर्तते।
एवञ्च अधिमासः नाम असङ्क्रान्तिमासः यस्मिन् चान्द्रमासे सूर्यसङ्क्रान्तिर्न भवति सः अधिमासः। एषः अमावास्यायाः पुनश्च सङ्क्रमस्य च मध्ये अन्तरं वर्धमानं सत् वन्स् इन् 33 months एतादृशः अधिमासः निपत्ति। एतत् किञ्चित् मनसि भवतु। भवन्तः इन् एव्री 3rd year भवन्तः एकैकम् अधिमासं प्राप्तं भवन्तः द्रष्टुमपि शक्नुवन्ति। इयं रफ्ली अधिमासस्य परिकल्पना वर्तते। क्षयमासः इति अपरः कश्चन वर्तते। यथा असङ्क्रान्तिमासः तद्वत् अन्या काचित् स्थितिर्भवति द्विसङ्क्रान्तिमासः। द्विसङ्क्रान्तिमासो नाम एकस्मिन् चान्द्रमासे द्वयोः सूर्यसङ्क्रमयोः आगमनं द्विसङ्क्रान्तिमासः इत्युच्यते। द्वयोः सूर्यसङ्क्रान्त्योः आगमनम् अतः द्विसङ्क्रान्तिमासः क्षयाख्यः। कदाचित् इदम् अत्यन्तम् एतादृशी स्थितिः अत्यल्पा भवति। किमर्थं? वस्तुतः पश्यन्तु, सहजतया वाट् इस् नेचुरल्, चान्द्रमासस्य परिमाणं लघु वर्तते, सौरमासस्य परिमाणं महद्वर्तते। तर्हि एकस्मिन् सौरमासे सौरमासस्य कुक्षौ चान्द्रमासः पतितुं शक्नोति। तन्नाम सङ्क्रान्तितः अनन्तरम् इमीडियेट्ली अमावास्यातिथ्यन्तः पुनः नेक्स्ट् अमावास्यातिथ्यन्तः इमीडियेट्ली सङ्क्रान्तिः इति। तन्नाम सौरस्य कुक्षौ चान्द्रमासः पतितुं शक्नोति। पुनश्च चान्द्रमासस्य दैर्घ्यं 29.53 days इत्युक्तं खलु। इदमपि एवरेज्। यदि तस्मिन् मासे चन्द्रः वेगेन धावति, नाम चन्द्र एतत् एवरेज् मया उक्तं, यदा तु वेगाधिक्यं भवति तर्हि 29.2 days एव पर्याप्तानि भवन्ति चान्द्रमासं पूरयितुं। तदेव सौरमास दैर्घ्यं 30.43 इत्युक्तमस्ति। परन्तु भवन्तः पश्यन्तु यत् मेष वृषभादिषु मासेषु 31 days भवन्ति। तदेव वृश्चिके धनुषि वा 30 days एव भवन्ति। किमर्थं? मेषे वृषभे वा सूर्यः यदा भवति सः मन्दं गच्छति। तत्र सूर्यस्य गतौ अधिकः व्यत्यासः न भवति, परन्तु किञ्चिदिव सूर्यस्य गतौ व्यत्यासः भवति। यदा सूर्यः वृश्चिके धनुराशौ एवं मकर राशौ भवति तदानीं तस्य वेगः अधिकः। परन्तु मेषे वृषभे मिथुने वेगः न्यूनः। तेन कारणेन दिनेषु व्यत्यासः सञ्जायते। अत्र यदुक्तम् एतत् तावत् एवरेज् वेगः उक्तः वर्तते। चान्द्रमासेपि तथैव कदाचित् वेगाधिक्यं यदा, एवञ्च यदा चान्द्रमासे वेगाधिक्यं सौरमासे वेगाल्पत्वं तदानीं सौरमासस्य कुक्षौ चान्द्रमासः पतितुं शक्नोति। क्षयमासः इति स्थितिः का वर्तते? द्विसङ्क्रान्तिमासः इति चेत् चान्द्रमासस्य दैर्घ्यम् अधिकं स्यात्, सौरमासस्य दैर्घ्यम् अल्पं भवेत्। तादृशी स्थितिस्तु अत्यल्पं। तन्नाम समाने काले चन्द्रः मन्दं गच्छेत्, सूर्यः वेगेन गच्छेत्। एतदुभयं समानकाले भवेत्। अत्र द्विसङ्क्रान्तिमासः यदि भवेत् तर्हि तत्र आवश्यकता द्वयं वर्तते। चन्द्रः मन्दं गच्छेत्, सूर्यः वेगेन गच्छेत्। सूर्यस्य वेगेन क्रमणेन सङ्क्रान्तिद्वयम् अल्पीयसाकालेन सम्भवति। तर्हि सूर्यः वेगेन गच्छेत्। एतदुभयं समाने काले भवेत्। एतावत् कण्डीषन्स् वर्तन्ते। अतः एतत् अत्यल्पम्। अतः क्षयाख्यः कदाचित् इत्युक्ते। कुवेदेन्दुवर्षैः क्वचित् गोकुभिश्च इत्यपि उच्यते। कुवेदेन्दुवर्षैः कदाचित् कुवेदेन्दुवर्षैः 141 वर्षेषु एकवारं क्षयमासः भवति। क्वचित् गोकुभिश्च 19 वर्षेषु अपि 19 वर्षेषु अपि कदाचित् क्षयमासः सम्पतति। तथा यदा भवति तदा वर्षमध्ये अधिमासद्वयम् इत्यपि उच्यते। तादृश क्षयमासः यदा भवति तदानीं वर्षमध्ये अधिमासद्वयम् एकः क्षयमासः इति स्थितिरपि सम्भवति। एतादृशी स्थितिः अत्यन्तं विरला इति आचार्यः स्वयं निगदति। भवतु एतावत्। पुनश्च क्षयः कार्तिक आदित्रयेनान्यतः स्यात्। क्षयमासः कार्तिकः
मार्गशीर्षः पौषः एतेष्वेव भवति। किमर्थमिति चेत् सूर्यस्य वेगः तेष्वेव, तन्नाम वृश्चिकः धनुः तेष्वेव राशिषु सूर्यस्य वेगः अधिकः भवति। तस्मिन् काले कार्तिकः मार्गशीर्षः पौषः एते मासाः भवन्ति। तस्मात् हेतुः तथा उक्तं वर्तते। अस्तु, एतावानंशः क्षयमाससम्बद्धः वर्तते। इदानीम् अग्रे गच्छेम। ऋतुः इति वयं जानीमः एव। ऋतुविषये वेदेषु तावत् ऋतुपरिकल्पना एवम् उक्ता वर्तते। मधुश्च माधवश्च वासन्तिका ऋतुः इति। मधुः माधवः चैत्रवैशाखौ वसंत ऋतुः। षट् ऋतवः चैत्रवैशाखौ वसन्तः, ज्येष्ठ आषाढ़ाभ्यां ग्रीष्मः, श्रावण भाद्रपदाभ्यां वर्षा, आश्वयुज कार्तिकाभ्यां शरत्, मार्गशीर्ष पौषाभ्यां हेमन्तः, माघ फाल्गुनाभ्यां शिशिरः इति दाक्षिणात्येषु प्रसिद्धि। किंच उत्तर भारते तावत् एतादृश परिकल्पना वर्तते यत् मकर कुंभौ शिशिरः, तन्नाम सौर परिकल्पनया तन्नाम सौर मासाधारेण ऋतुपरिकल्पना। मकर कुंभौ शिशिरः, तन्नाम सूर्यः मकरे कुंभे च एतयोर्द्वयो राश्योः यदा भवति तदानीं शिशिर ऋतुः। मकर कुंभाभ्यां शिशिरः। मीनमेषौ वसन्तः, मीनमेषाभ्यां तन्नाम मीनराशौ मेषराशौ च यदा सूर्यः भवति तदानीं वसन्त ऋतुः। वृषभे मिथुने च यदा सूर्यो भवति तदानीं ग्रीष्मः। कर्कसिंहयोः यदा सूर्यो भवति तदानीं वर्षा। कन्यातुलयोः शरत्, वृश्चिकधनुषोः हेमन्तः इति अत्र प्रमाणम् अत्र वर्तते। द्विराशिनाथा ऋतवः ततोऽपि शिशिरादयः। अत्र पश्यन्तु, शिशिरादयः ऋतुकल्पना तन्नाम ऋतु संकीर्तनं शिशिरादिकृतं वर्तते। वयं वसन्तः ग्रीष्मः इति वदामः, अत्र शिशिरक्रमेण आदौ शिशिरः तदनन्तरं वसन्तः इत्यपि उक्तं वर्तते। तत्र कारणमिदमस्ति। शिशिरः आदौ एतदर्थं गृहीतः यदत्र पश्यन्तु, मकरकुम्भाभ्यां शिशिरः। मकरं यदा प्रपन्नः भवति सूर्यः तदानीम् उत्तरायणस्य आरम्भः। मकरं यदा प्रपन्नः भवति तदा उत्तरायणस्य आरम्भः। उत्तरायणारम्भे वर्षारम्भः इति काचन परिकल्पना मया उक्ता वर्तते खलु, काचित् कश्चिदाचारः। तदपि वेदाङ्गज्योतिषे वयं द्रष्टुं शक्नुमः। माघशुक्लप्रपन्नस्य इति उक्तं वर्तते। माघमासः मकरमासे सङ्गच्छते। एवञ्च वयं मकरादिं अत्र ऋतुगणनायां मकरादिक्रमेण यत् स्वीकृतं वर्तते, शिशिरादिक्रमः यः स्वीकृतो वर्तते तत् मकरात् स्वीकृतिः। मकरः किमर्थं स्वीकृतः इति चेत् मकरादितः उत्तरायणस्य परिगणना क्रियते स्म इति हेतुः। एतत् अपि मनसि अस्माभिः कर्तव्यम्। एवञ्च एतादृशं वैविध्यम् अपि च ऋतुपरिवर्तने सीजन् परिवर्तनं वस्तुतः सूर्यसञ्चारेण भवति। तस्मात् हेतोः सूर्यः ग्रीष्म ऋतौ तावत् सूर्यः अस्माकं खमध्यासन्नः भवति। सूर्यस्य किरणाः साक्षात् निपतन्ति, तस्मात् ग्रीष्म ऋतु। तदेव इदं तावत् यदा सूर्यः हेमन्ते शिशिरे वा भवति, अथवा यदा तावत् सूर्यः दक्षिणायने बहु दूरं गतवान् भवति तदानीं कमध्यात् दक्षिणायने सूर्यः कमध्यात् अत्यधिकम् अवनतः भवति। तत्सर्वम् अयनपरिकल्पना अस्माकं यदा सुष्ठु भविष्यति तदानीम् एते केचन अंशाः स्फुटाः भवन्ति। अग्रिमायां कक्षायाम् एव अहम् अयनविषये चर्चां करिष्यामि, तत्र किञ्चित् विस्तृतम् इदं करिष्यामि। एवञ्च सूर्यसम्बन्धेन ऋतुपरिकल्पना वस्तुतः समुचिता भवति। अपि च मकरकुम्भौ इत्यनेन अस्माभिः सायनमकरराशिः सायनकुम्भराशिश्च ग्राह्यः। सर्वत्रापि निरयण संक्रान्तयः अस्माभिर्न ग्राह्याः। तद्विषयेपि अहम् उत्तरत्र कथयिष्यामि। एवञ्च द्विराशिनाथा ऋतवः ततोऽपि शिशिरादयः मेषादयो द्वादशैते मासास्तैरेव वत्सरः इत्युक्तमपि द्रष्टुं शक्यते। एवञ्च अस्मिन् अंशेऽपि तन्नाम
सौराणां सौरमानेन ऋतुकल्पनापि वर्तते, यद् रूढिर्वर्तते तत्रापि प्रमाणं वयं प्राचीनेषु ग्रन्थेषु द्रष्टुं शक्नुमः इति तत्र आशयः। अग्रे गच्छेम। इतोपि एकं विषयं चर्चयित्वा अद्यतनं विषयम् उपसंहरामि, तदूर्ध्वं प्रश्नान् अहम् आददे। इदं किञ्चित् स्वारस्यं, नाम सङ्क्रान्ति पुण्यकालः इति कश्चन कथ्यते। भवद्भिः ज्ञातं स्यात् यत् सूर्यसङ्क्रान्तिः यस्मिन् काले भवति, उदाहरणार्थं सङ्क्रान्तिकालोऽपि पञ्चाङ्गे निर्दिष्टः भवति। अस्मिन् दिवसे सूर्योदयात् 15 घटिकाः 40 विघटिकाश्च यदा अतीताः भवन्ति तदानीं मेषसङ्क्रान्तिः इति उल्लिखितं भवति। तन्नाम सूर्यः मेषराशिं प्रविशति, मेषसङ्क्रान्तिर्नाम मीनमपहाय मेषं प्रविशति अस्मिन् समये इति वयं वदामः। पञ्चाङ्गे निर्दिष्टं भवति। अत्यधिकं भवन्तः तन्नाम पञ्चाङ्गं पश्यन्तु। तत्र पञ्चाङ्गे यदि कुत्रापि जिज्ञासा वर्तते तर्हि पृच्छन्तु। पञ्चाङ्गस्य तत्र गणित रहस्यं वदामि, परन्तु पञ्चाङ्गपरिचयः यः वर्तते तत्र 27 योगाः करणानि तत्सर्वं भवन्तः स्वयमेव जानन्तु। यदि कापि जिज्ञासा तत्र वर्तते तर्हि कालसम्बन्धे जिज्ञासा इति वर्तते तर्हि वयं परिहर्तुं शक्ष्यामः कक्षा। अपि च मम मेल ऐडी कोर्स पेज अस्ति खलु, संस्कृत फ्रॉम होम इत्यत्र कोर्स पेज अस्ति खलु, तत्र मम मेल ऐडी अपि तत्र तैः संविभक्तमस्ति। तत्र भवन्तः गत्वा यदि पश्यन्ति मम मेल ऐडी अपि प्राप्तं भवति। भवतां जिज्ञासाः भवन्तः तत्र प्रेषयितुं शक्ष्यन्ति। एवञ्च इदानीं तत्र सङ्क्रान्तिविषये अपरं स्वारस्यं वर्तते। धर्मशास्त्रेषु मुहूर्तग्रन्थेषु अपि रविसङ्क्रमणात् पूर्वं परतश्चापि 16 घटिकाश्च विवर्ज्याः स्युः इत्युच्यते। संक्रमणकालः यः निर्दिष्टः भवति ततः पूर्वं पश्चाच्च 16 घटिकाः पुण्यकालः इत्युच्यते। तन्नाम पूर्वं संक्रान्तिः यदि 9:30 PM इत्यस्मिन् समये यदि भविष्यति, अद्य सिंहसङ्क्रान्तिः 9:30 PM इत्यस्मिन् समये यदि भविष्यति तर्हि ततः पूर्वं 16 घटिकाः पश्चात् 16 घटिकाश्च पुण्यकालः इत्युक्तं वर्तते। 16 घटिकाः नाम 5 hours 24 minutes भवन्ति। पश्यन्तु, तन्नाम 10 घटिकाः नाम 4 hours, 60 घटिकाः 24 hours, 10 घटिकाः 4 hours, 5 घटिकाः 2 hours, 5 घटिकाः नाम 2 hours, एवञ्च 10 + 5 + 1, अतः 4 hours 2 hours 24 minutes, एवञ्च 6 hours 16 घटिकाः नाम 6 hours 24 minutes भवति। पूर्वं नाम सङ्क्रान्तिकालतः पूर्वं पश्चाच्च एतावान् कालः पुण्यकालः इत्युच्यते। एषः शुभकर्मसु न ग्राह्यः, तन्नाम संस्काराः अथवा काम्यकर्मसु एते अयं कालः न ग्राह्यः इत्यर्थः। पुण्यकर्माणि कर्तव्यानि, स्नानं दानं जपः श्राद्धम् एतानि कर्माणि कर्तव्यानि सङ्क्रान्तिकाले। इदानीम् अयं कालः 16 घटिकाः इति कालः कथं प्राप्तः इति जिज्ञासा उदीयात्। तत्र वस्तुतः इदं खगोलशास्त्रीयमेव, तत्र खगोलशास्त्रीयः उपपत्तिर्वर्तते। कथमिति चेत् इदानीं सूर्यसङ्क्रान्तिः इति वयं वदामः खलु, तत् सूर्यबिम्बस्य सूर्यवस्तुतः बिम्बरूपः, बिम्बस्य मध्यं बिम्बस्य केन्द्रं यदा राश्यन्तरं प्रविशति तद्वयं सङ्क्रान्तिः इति वदामः। अवगतमिति न? बिम्बस्य केन्द्रं, बिम्बं तावत् तत्रापि वृत्ताकारं वयं पश्यामः, गोलाकारं तु वयं न पश्यामः इतः यदा भूमितः यदा पश्यामः, परन्तु वृत्ताकारं पश्यामः। अतः सूर्यबिम्बस्य यद् वृत्तं वर्तते तस्य केन्द्रं यदा राश्यन्तरं प्रविशति सः कालः सङ्क्रान्तिशब्देन निर्दिष्टः भवति पञ्चाङ्गेषु। परन्तु बिम्बस्य परिधिः ततः पूर्वमेव राश्यन्तरं प्रवेष्टुम् आरब्धवान् भवति खलु। बिम्बस्य केन्द्रं तस्मिन् काले, परन्तु बिम्बस्य परिधिः ततः किञ्चित् पूर्वमेव प्रवेष्टुम् आरब्धवान् भवति।
बिम्बमध्यप्रवेशकालः सङ्क्रान्तिशब्देन कथ्यते। तदनन्तरम् अवशिष्टः पश्चिमभागः बिम्बस्य अवशिष्टः यः भागः वर्तते सोऽपि तन्नाम सङ्क्रान्तिकालात् अनन्तरमपि कञ्चित् कालं सः कश्चन भागः पूर्वस्मिन्नेव राशौ भवति। अवगतमिति मन्ये। बिम्बस्य केन्द्रं यस्मिन् काले प्रविष्टम् इति वयं वदामः सङ्क्रान्तिशब्देन ततः पूर्वमेव बिम्बस्य परिधिः तन्नाम ततः पूर्वमेव तद्बिम्बं राश्यन्तरं प्रवेष्टुम् आरब्धवत् भवति। संक्रमणकालः यः निर्दिष्टः भवति ततः अनन्तरमपि बिम्बस्य अवशिष्टः भागः इतोपि पूर्वस्मिन्नेव राशौ भवति इतोपि इदं भवति। एवञ्च तर्हि संक्रान्तिकालः कः इति चेत् रविबिम्बस्य परिधेः बिम्बपरिधेः पूर्वः भागः यः वर्तते तस्य प्रवेशः यस्मिन् काले भवति तदारभ्य बिम्बपरिधेः पश्चिमभागः यः भवति तस्य राश्यन्तर प्रवेशपर्यन्तम् एवञ्च आहत्य समग्रं बिम्बं राश्यन्तरं यदा प्रविष्टं भवति तावान् कालः बिम्बस्य पूर्वपरिधिम् आरभ्य पश्चिमपरिधिं यावत् समग्रं बिम्बं राश्यन्तरं प्रवेष्टुं यावान् कालः भवति तावान् वस्तुतः सङ्क्रान्तिकालः। इदानीं तावान् सः कियान् कालः इति जिज्ञासायां रफ्लि सूर्यस्य बिम्बमानं यद्वर्तते तत्र इदानीं क्रान्तिवृत्ते यद्वयं पश्यामः क्रान्तिवृत्ते सूर्यं पश्यामः खलु तत्र वृत्ते 32 कलाः सूर्यबिम्बस्य बिम्बस्य एक पूर्वबिन्दुतः पश्चिमबिन्दुपर्यन्तं तत्र इदं भवति खलु डयामीटर् भवति खलु व्यासः बिम्बस्य व्यासमानं 32 कलाः तन्नाम क्रान्तिवृत्ते 32 कलाः व्याप्य सूर्यबिम्बं तिष्ठति। इदं मध्यममानेन उच्यते। सूर्यः भूमेः दूरगतः यदा भवति तदानीं बिम्बमानम् इतोपि 32 तः अपि न्यूनं भवति। भूमेः समीपवर्ती यदा भवति तदानीं बिम्बमानं 32 तः अपि 32 कलाभ्यः अधिकं भवति। मध्यममानेन 32 कलाः इत्युच्यते। मध्यममानेन रविः प्रतिदिवसं 60 कलाः गच्छति। इदमपि मध्यममानेन सूर्यबिम्बकलाः 32 मध्यममानेन रविगतिकलाः 60। तर्हि एकस्मिन् दिवसे 60 घटिकाः भवन्ति। सः एकस्मिन् दिवसे 60 कलाः क्राम्यति। तर्हि एकया घटिकया एकां कलां क्रान्तवान् भवति। एवं खलु सूर्यस्य एककला भोगार्थं टू मूव 1 मिनिट इन एक्लिप्टिक सूर्यः क्रांतिवृत्ते एकां कलाम् अग्रे गन्तुम् एकां घटिकां स्वीकरोति। तर्हि 32 कलाः इत्युक्तमस्ति खलु रविबिम्बकलाः। 32 कलाः क्रान्तुं कियान् समयः आवश्यकः? 32 घटिकाः आवश्यक्यः। अवगतमिति मन्ये। एकस्मिन् दिवसे 60 घटिकाः। एकस्मिन् दिवसे सूर्यः 60 कलाः गच्छति। तर्हि एकया घटिकया एकां कलां क्रान्तवान् भवति इति वयं वक्तुं शक्नुमः। अथवा एकां कलां भोक्तुम् एकां घटिकां स्वीकरोति इति वक्तुं शक्नुमः। तर्हि 32 कलाः याः सन्ति रविबिम्बस्य तावत्यः कलाः यदि राष्ट्रन्तरं प्राप्नुयुः तर्हि 32 घटिकाः आवश्यक्याः। अतः संक्रांति पुण्यकालः 32 घटिकाः। तर्हि मध्यमबिन्दोः राश्यन्तरप्रवेशः अस्माभिः उच्यते। तर्हि मध्यमबिन्दोः तत्र मध्यकालः संक्रांति मध्यकालः कः? 32 इत्यस्य अर्थं 16 घटिकाः पूर्वं 16 घटिकाः पश्चात्। यदि भवन्तः तस्मात् हेतोः 16 घटिकाः इत्युक्तं। परन्तु यदि भवन्तः स्फुटपुण्यकालं यदि प्राप्तुमिच्छन्ति तर्हि तस्यापि सूत्रमुक्तं वर्तते। अर्कमान कलाषष्ट्या गुणिता भुक्तिभाजिताः इत्युक्तं वर्तते। सूर्यबिम्बस्य कलाः 6 गुणिताः तस्य स्फुटगत्या तद्दिवसीयगत्या यदा भाजिताः भवन्ति
तदानीं स्फुटपुण्यकालः प्राप्तः भवति। परन्तु केवलं तत्र सूक्ष्मगणितम् इदानीं नावश्यकम्। पश्यन्तु, एवं षोडशघटिकाः इति यदुक्तं तत्रापि बिम्बस्य सूर्यबिम्बस्य तत्र डयामीटर् कियद् वर्तते तत् चन्द्रकक्षायाम् इत्यपि उच्यते, तदपि वयम् उत्तरत्र द्रक्ष्यामः। चन्द्र तत् डयामीटर् कियदस्ति, सूर्यचन्द्रबिम्बस्य डयामीटर् कियद् भवति, एतादृशगणना अपि एक्युरेट्लि कृता द्रष्टुं शक्यते। एतावदुक्त्वा अद्यतनं विषयमहम् उपसंहरामि। यदि अत्र प्रश्नाः सन्ति तर्हि अधुनैव 6:58 अभवत्। यदि प्रश्नाः सन्ति, अत्र कश्चन प्रश्नः, हाउ डिड यू गेट द नंबर 8,800 मिनिट्स व्हेन यू वर एक्सप्लेनिंग अबाउट द सूर्य मूवमेंट? मन्ये एकः राशिः 1800 मिनिट्स इति मया उक्तम् इति मन्ये। भवती हैंड रेस क्रियते करोति चेत् अहं वक्तुम् अत्र इदं कुर्याम्। अन्येपि एकेपि यदि प्रष्टुम् इच्छन्ति तर्हि हैंड रेस कुर्वन्तु, तदा अहम् अन्म्यूट् करिष्यामि। यस् शरणजी। तर्हि मम प्रश्नः, तर्हि 32 घटिकाः इस् दि टैम् प्रथम बिन्दु सूर्यबिम्बस्य प्रथम बिन्दु राशि मध्ये प्रविशते, पुनराय शेष बिन्दु राशि मध्ये प्रविशते। एतत् राइट? एवं तन्नाम संक्रान्तिकालः यः पञ्चाङ्गे निर्दिष्टः भवति, ततः 16 घटिकाभ्यः पूर्वमेव तस्य बिम्बस्य परिधिबिन्दुः, सूर्यबिम्बस्य परिधिबिन्दुः, तः पूर्वबिन्दुः इति उच्यते। सूर्यः पूर्वाभिमुखं गच्छति खलु, राशयः क्रमेण सन्निविष्टाः। तर्हि पूर्वबिन्दोः राश्यन्तरे प्रवेशः, तदनन्तरं 32 घटिकाभ्यः अनन्तरमेव सम्पूर्णस्य सूर्यबिम्बस्य राश्यन्तरप्रवेशः सम्पन्नः भवति। अस्तु अस्तु, तर्हि एतत् कालं पुण्यकालः, तावान् कालः पुण्यकालः। यदि सूक्ष्मपुण्यकालः, तत्र वस्तुतः मया अन्यदपि उक्तं खलु, तन्नाम सूक्ष्मपुण्यकालार्थम् एतद् गणितं कर्तव्यम् इत्युक्तं खलु मया। तन्नाम सूर्यस्य बिम्बप्रमाण स्फुटबिम्बप्रमाणं तत् षष्ट्या संगुण्य सूर्यस्य स्फुटगत्या भाजनीयमिति। You will not get much difference in Vigatikas. You will get the difference. Kevalam in some minutes you will get the difference, so it is negligible. Tasmat अस्तु, धन्यवादः। अस्तु। अपि च जयरामवर्यः संक्रान्तिपदस्य मूलं किमिति पृष्टवान् अस्ति। संक्रान्तिः एवं सम् इत्युपसर्गः, क्रमुपादविक्षेपे इति धातुः, क्तिन् प्रत्ययः, संक्रान्तिः। संक्रमणं नाम क्रॉसिंग इत्यर्थः। राश्यन्तर प्रवेशः नाम एकं राशिं क्रॉस कृत्वा राश्यन्तरं प्रविशति खलु, तत् संक्रान्तिः इत्युच्यते। संक्रमणं, संक्रमः एते शब्दाः अपि तस्मिन् अर्थे प्रयुज्यन्ते। त्रुटिः लघुतम परिमाणं विदितम् अस्ति, तस्य प्रयोजनं किं, कुत्र उपयुज्यम्? योगि प्रत्यक्ष इति उच्यते तद्विषये। तन्नाम व्यावहारिकाः कालाः असुतः आरभ्य अन्ये सूक्ष्मकालभेदाः वस्तुतः योगिभिः प्रत्यक्षीक्रियन्ते, तैः समाध्यवस्थायां ते कालभेदाः अनुभूयन्ते। तस्मात् हेतोः तस्य परिचयः अत्र कृतो वर्तते। अस्माकं व्यवहारे प्रयोजनं नास्ति इत्येव। What is the difference between Sayana and Nirayana system? That I will explain in our next class. So next class will be on next Wednesday. सोमवासरः स्वातन्त्र्यमहोत्सवः अस्ति। तस्मिन् दिवसे अहं कक्षां न स्वीकरिष्यामि। बुधवासरे अग्रिमा कक्षा भविष्यति। तदपि नोट् कुर्वन्तु। ईमेल आल्सो विल बी सेंट टू यू। अस्तु, तर्हि अद्य कक्षां चर्चां समापयिष्यामि। अग्रिमा कक्षायां प्रायेण भगणो नामकः, अहर्गणः नामकः, पुनः मध्यमग्रहणं, मध्यमगणितं, स्फुटगणितं चेति कथं तत्र इदं कृतमस्ति, तादृशान् अंशान् किञ्चित् वयं पश्येम। अपि च शरः, पुनः तत्र मन्दोच्चं, शीघ्रोच्चम् इत्यादिकाः परिकल्पनाः कृताः सन्ति। ताः परिकल्पनाः पश्यामश्चेत् दीर्घवृत्ताकारेण ग्रहाणां परिभ्रमणमिति प्राचीनानां कल्पना आसीत् इत्यपि वयं ज्ञातुं शक्ष्यामः। तादृशान् अंशान् वयं पश्येम।
तेन सह तदूर्ध्वं तदग्रिमकक्षायाम् अयनविषयेपि वयं चर्चां करिष्यामः। तदनन्तरम् अक्षांशज्ञानं कथं कस्यचित् प्रदेशस्य, एवं ग्रहणविषयेपि किञ्चिदिव तत्र गणितविधयः के कथं कृताः सन्ति इति किञ्चिदिव पश्येम। अस्तु, श्रीगुरुभ्यो नमः।